1,00,000 సార్లు స్వామివారికి అర్చన అనేది మొదలవుతుంది. అది ఎలాగయ్యా అంటే స్వామివారికి 1,00,000 నామాలతోటి ఈ యొక్క బిల్వపత్రితో అర్చన చేయడం జరుగుతుంది. అంటే శివ సహస్రనామాలు అని చెప్పేసి ఉంటాయి, 1000 నామాలు. ఆ యొక్క 1000 నామాలని కూడా ఒకసారి చదివితే లోపల 5 బ్రాహ్మణులు, బయట 5 బ్రాహ్మణులు, మొత్తం 10 మంది కలిపి ఆ యొక్క సహస్రనామాలను చదువుతూ చేసినట్లయితే కనుక 10,000 లెక్క అవుతుందండి. ఆ విధంగా 10 మంది బ్రాహ్మణులు 10 సార్లు సహస్రనామావళి చేసడం వల్ల ఈ యొక్క 1,00,000 బిల్వార్చన అనేటటువంటి కార్యక్రమం పూర్తవుతుంది. అయితే ఈ యొక్క 1,00,000 బిల్వార్చన చేయడం వల్ల మనం చేసినటువంటి మహామహా పాపాలన్నీ కూడా తొలగిపోతాయి. కావున 50 మంది భక్తులు కూడా ఎటువంటి ఇతర ఆలోచనలు, ఎటువంటి ఇతర ధ్యాసలు కూడా లేకుండా చక్కగా ఆ యొక్క పత్రి ఏదైతే ఉన్నదో దాన్ని కొంచెం కొంచెం చేతిలో పట్టుకోండి. అంతా అయిన తర్వాత యొక్క గురువు గారు ఏమి చేయాలన్నది చెప్తారు. లోపల చక్కగా గురువు గారులందరూ కూడా ఆ యొక్క బిల్వ పత్రితోటి అర్చన చేస్తూ ఉంటారు. కావున 50 మంది భక్తులు కూడా ఎటువంటి ఆలోచనలు లేకుండా పూర్తి భక్తి శ్రద్ధలతోటి ఏకాగ్ర చిత్తంతో మనసులో ఓం నమః శివాయ, ఓం నమః శివాయ, ఓం నమః శివాయ అనుకుంటూ జరిగేటటువంటి అర్చనని శ్రద్ధగా చూస్తూ ఉన్నారండి. హర హర మహాదేవ, హర హర మహాదేవ. సంఖ్యాకాల భైరవ దర్శనం ప్రజాకే మాధవం దృష్ట్వా సహదేవీ చ నందివాహనమేవ చ అశ్వమేవ సర్వాంగం ఓం నిధనపతయే నమః. ఓం నిధనపదాంతికాయ నమః. ఊర్ధ్వాయ నమః. ఊర్ధ్వలింగాయ నమః. లింగాయ నమః. హిరణ్యాయ నమః. హిరణ్యలింగాయ నమః. లింగాయ నమః. సువర్ణాయ నమః. సువర్ణలింగాయ నమః. ఓం దివ్యాయ నమః. ఓం నమః శివాయ. దివ్యలింగాయ నమః. ఓం నమః శివాయ. శివాయ నమః. ఓం నమః శివాయ. లింగాయ నమః. ఓం నమః శివాయ. శివాయ నమః. నమః ఓం శివాయ. సర్వలింగాయ నమః. ఓం నమః శివాయ. శివాయ నమః. ఓం శివాయ నమః. ఓం భవాయ నమః, ఓం శివాయ నమః, ఓం హరాయ నమః, ఓం రుద్రాయ నమః, ఓం పుష్కలాయ నమః, ఓం పురుషోత్తమాయ నమః, ఓం అగ్రగణ్యాయ నమః, ఓం సదాచారాయ నమః, ఓం శర్వాయ నమః, ఓం శంభవే నమః, ఓం మహేశ్వరాయ నమః, ఓం ఈశ్వరాయ నమః, ఓం స్థాణవే నమః, ఓం ఈశానాయ నమః, ఓం సహస్రాక్షాయ నమః, ఓం సహస్రపదే నమః, ఓం వరీయసే నమః, ఓం వరదాయ నమః, ఓం వంధ్యాయ నమః, ఓం శంకరాయ నమః, ఓం పరమేశ్వరాయ నమః, ఓం గంగాధరాయ నమః, ఓం శూలగంధరాయ నమః, ఓం పరార్థక ప్రయోజనాయ నమః, ఓం సర్వజ్ఞాయ నమః, ఓం సర్వదేవాదయ నమః, ఓం గిరిధన్వినే నమః, ఓం జటాధరాయ నమః, ఓం చంద్రాపీడాయ నమః, ఓం చంద్రమౌళయ నమః, ఓం విదుషే నమః, ఓం విశ్వామహేశ్వరాయ నమః, ఓం వేదాంత సారసందోహాయ నమః, ఓం కుపారిణే నమః, ఓం నీలలోహితాయ నమః, ఓం ధానాధారాయ నమః, ఓం ఛేద్యాయ నమః, ఓం గౌరీభద్రాయ నమః, ఓం గణేశ్వరాయ నమః, ఓం అష్టమూర్తయే నమః, ఓం విశ్వమూర్తయే నమః, ఓం త్రివర్గాయ నమః, ఓం స్వర్గసాధనాయ నమః, ఓం జ్ఞానమద్యాయ నమః, ఓం త్రిభద్రాయ నమః, ఓం దేవదేవాయ నమః, ఓం త్రిలోచనాయ నమః, ఓం వామదేవాయ నమః, ఓం మహాదేవాయ నమః, ఓం పటవే నమః, ఓం పరివృధాయ నమః, ఓం విశ్వరూపాయ నమః, ఓం విరూపాక్షాయ నమః, ఓం వాగీశాయ నమః, ఓం శుచిపుత్రాయ నమః, ఓం సర్వప్రమాణోత్పాదనే నమః, ఓం వృషాంకాయ నమః, ఓం వృషవాహనాయ నమః, ఓం ఈశాయ నమః, ఓం పినాకినే నమః, ఓం ఖట్వాంగినే నమః, ఓం చంద్రవేశాయ నమః, ఓం చిరంతనాయ నమః, ఓం మనోహరాయ నమః, ఓం మహాయోగినే నమః, ఓం స్థిరాయ నమః, ఓం బ్రహ్మాంగధూర్జతనే నమః, ఓం కారకారాయ నమః, ఓం మృత్యువాసే నమః, ఓం శుభదాయ నమః, ఓం సర్వాత్మనాయ నమః, ఓం నాగజుడాయ నమః, ఓం సుచక్షిష్యాయ నమః, ఓం దూర్వ్యాసాయ నమః, ఓం పురవాసాయ నమః, ఓం దుర్గాయుధాయ నమః, ఓం స్కందగురవే నమః, ఓం పరమేష్ఠినే నమః, ఓం పరాయణాయ నమః, ఓం అనాదిమధ్యాది ధనాయ నమః, ఓం గిరీశాయ నమః, ఓం గిరిజాంధవాయ నమః, ఓం కుబేరబంధవే నమః, ఓం శ్రీకంఠాయ నమః, ఓం లోకవర్ణోత్తమాయ నమః, ఓం మృడాయ నమః, ఓం సామాన్యదండాయ నమః, ఓం గోదండనే నమః, ఓం నీలకంఠాయ నమః, ఓం పరశునే నమః, ఓం విశాలాక్షాయ నమః, ఓం మృగవ్యాధాయ నమః, ఓం సురేశాయ నమః, ఓం సురేశాయ నమః, ఓం సూర్యదాపనాయ నమః, ఓం ధర్మసామ్నే నమః, ఓం క్షమాక్షేత్రాయ నమః, ఓం భగవతే నమః, ఓం భగనేంద్రవత్య నమః, ఓం ఉగ్రాయ నమః, పశుపతే నమః, ఓం దార్ష్యాయ నమః, ఓం ప్రియభక్త ప్రియావరదాయ నమః, ఓం దాంతాయ నమః, ఓం దయాకరాయ నమః, ఓం దక్షాయ నమః, ఓం కవర్దినే నమః, ఓం కామశాసనాయ నమః, ఓం ఈశాన్యాయ నమః, ఓం ద్రక్ష్యాయ నమః, ఓం శ్మశానస్థాయ నమః, ఓం మహేశ్వరాయ నమః, ఓం లోకకర్మణే నమః, ఓం భూతపతये నమః, ఓం మహాకర్మణే నమః, ఓం మహౌషధాయ నమః, ఓం ఉత్తరాలోభూతये నమః, ఓం గోత్రాయ నమః, ఓం జ్ఞానజ్ఞాయ నమః, ఓం పరాధరాయ నమః, ఓం సిద్ధయే నమః, ఓం స్నేహయే నమః, ఓం సిద్ధార్థనే నమః, ఓం సోమాయ నమః, ఓం సోమృతాయ నమః, ఓం సుఖనే నమః, ఓం సోమపాయ నమః, ఓం మృతపాయ నమః, ఓం సౌమ్యాయ నమః, ఓం మహానీతये నమః, ఓం మహా. मतवे नमः ॐ जातशत्रुवे नमः ॐ लोकसम्भवाय नमः ॐ लोकसम्भाव्याय नमः ॐ हव्यवाहनाय नमः ॐ लोककाराय नमः ॐ वेदकाराय नमः ॐ सूत्रकाराय नमः ॐ लाभाय नमः ॐ महर्षिकपिलाय नमः ॐ काव्याय नमः ॐ विश्वेतनलोचनाय नमः ॐ पिनाकपाणिये नमः ॐ भूदेवाय स्वरीरकृते नमः ॐ भूदेवाय स्वस्तिकृते नमः ॐ स्वस्तिभुजे नमः ॐ शुभाय नमः ॐ धात्रीधामकराय नमः ॐ सर्वस्मै नमः ॐ सर्वस्मै नमः ॐ शिवाय नमः ॐ सर्वदाय नमः ॐ सर्वोचराय नमः ॐ ब्रह्मसृजे नमः ॐ विष्णुसृजे स्वर्गाय नमः ॐ कार्णिकाय कर्णिकारप्रियाय नमः ॐ कवये नमः ॐ शुभाय नमः ॐ विश्वाखाय नमः ॐ घोषाखाय नमः ॐ शिवाय नमः ॐ भेषजेनोत्तमाय नमः ॐ गङ्गाप्रबोधकाय नमः ॐ भव्याय नमः ॐ पुष्कराक्षाय स्थपतये नमः ॐ स्थिराय नमः ॐ विजितात्मने नमः ॐ विधेयात्मने नमः ॐ भूतवाहनसारथये नमः ॐ शरणाय नमः ॐ कनकाय नमः ॐ सत्कीर्तये नमः ॐ शिवसंशयाय नमः ॐ कामदेहाय नमः ॐ कामबालाय नमः ॐ भस्मोद्दुरित विग्रहाय नमः ॐ भस्मप्रियाय नमः ॐ भस्मशायिने नमः ॐ कमनीकान्ताय नमः ॐ कृतागमाय नमः ॐ सदावृत्तये नमः ॐ निवृत्त्यात्मने नमः ॐ ब्रह्मसम्पूज्याय नमः ॐ सदाशिवाय नमः ॐ सकलकषाय नमः ॐ दुर्बाहवे नमः ॐ विश्वासाय नमः ॐ दर्प्रियाय नमः ॐ दुर्बलाय नमः ॐ दुर्गमाय नमः ॐ दुरयाय नमः ॐ सर्वाय दुर्गाय नमः ॐ अध्याप्रयोगनिलयाय नमः ॐ स्वतन्त्रये नमः ॐ तन्तुप्रध्वनाय नमः ॐ शुभाङ्गयोगसारङ्गाय नमः ॐ जगदीशाय नमः ॐ जनार्दनाय नमः ॐ भस्मशुद्धिकराय नमः ॐ मेरवे नमः ॐ ओजस्विने नमः ॐ शुद्धविग्रहाय नमः ॐ हिरण्यरेतसे नमः ॐ धरणये नमः ॐ मरीचये नमः ॐ ॐ महिमालयाय नमः ॐ महाद्रवाय नमः ॐ महाकर्ताय नमः ॐ सिद्धिवृन्दारङ्गादाय नमः ॐ व्याघ्रचर्मधराय नमः ॐ व्याघ्ने नमः ॐ महाभूताय नमः ॐ महान्धये नमः ॐ अमृतांशवे नमः ॐ अमृतवंशे नमः ॐ पञ्चयज्ञप्रभजनाय नमः ॐ पञ्चाशद्विंशतत्वस्थाय नमः ॐ पारिजाताय नमः ॐ परापराय नमः ॐ सुखदाय नमः ॐ सुप्रदाय नमः ॐ शूराय नमः ॐ वाग्मयैकनिधये नमः ॐ निधये नमः ॐ निधये नमः ॐ वर्णाश्रमगुरवे नमः ॐ वर्णवे नमः ॐ शत्रुजिते शत्रुदापनाय नमः ॐ अप्रमक्षाय नमः ॐ क्षमारहिताय नमः ॐ ज्ञानपदये नमः ॐ अचलाचलाय नमः ॐ प्रणयभूताय नमः ॐ दुर्ज्ञेशाय नमः ॐ सुवर्णाय नमः ॐ वायुवाहनाय नमः ॐ धनुर्धराय नमः ॐ धनुर्वेदाय नमः ॐ गणश्रयाय गणराशये नमः ॐ गणकराय नमः ॐ अनन्तदर्शये नमः ॐ जनानन्दाय नमः ॐ दण्डाय नमः ॐ दमयित्रेरवाय नमः ॐ अभिवाद्य महाकायाय नमः ॐ विश्वकर्मकाराय नमः ॐ वीतरागाय नमः ॐ विनीतात्मने नमः ॐ तपस्विने नमः ॐ भूतवाहनाय नमः उन्मत्तवेषाय नमः ॐ प्रसन्नाय नमः ॐ जितकामाय नमः ॐ जलप्रियाय नमः ॐ कल्याणवर्धने नमः ॐ कल्पाय नमः ॐ सर्वलोकप्रजापतये नमः ॐ तपस्विने नमः ॐ तारकाय नमः ॐ तारकाय नमः ॐ धीमते नमः ॐ प्रभानुभवाय नमः ॐ अव्ययाय नमः ॐ लोकपालकाय नमः ॐ अन्तर्हितात्मने नमः ॐ कल्पादये नमः ॐ कमलेक्षणाय नमः ॐ वेदशास्त्रतत्त्वज्ञाय नमः ॐ नियमाय नमः ॐ नियमाश्रयाय नमः ॐ राहवे नमः ॐ सूर्याय नमः ॐ शनये नमः ॐ केतवे नमः ॐ विरामाय नमः ॐ विजृम्भृच्छय नमः ॐ भक्तिगम्याय नमः ॐ परब्रह्मणे नमः ॐ मृगणादर्पणाय नमः ॐ मृगबाणार्पणाय नमः ॐ मघाय नमः ॐ मनुष्यरुद्रयाय नमः ॐ लयाय नमः ॐ स्वाम्याय नमः ॐ परमात्मने नमः ॐ जगत्पतये नमः ॐ सर्वकर्मकराय नमः ॐ दष्टाय नमः ॐ मङ्गलाय नमः ॐ मङ्गलप्रदाय नमः ॐ महातपसे नमः ॐ धीमतपसे नमः ॐ स्थविष्ठाय नमः ॐ स्थविराधवाय नमः ॐ अग्नये नमः ॐ संवत्सराय नमः ॐ याजाय व्याळाय नमः ॐ प्रमाणाय नमः ॐ परन्तपसे नमः ॐ संवत्पराक्रमाय नमः ॐ मन्त्राय नमः ॐ प्रत्ययाय नमः ॐ सर्वदर्शनाय नमः ॐ वराय नमः ॐ सर्वेश्वराय नमः ॐ सिद्धाय नमः ॐ महारेतसे नमः ॐ महाबलाय नमः ॐ योगिनी योग्याय नमः ॐ महादेवाय नमः ॐ शुद्धये नमः ॐ सर्वदये नमः ॐ अच्युताय नमः ॐ नमसे नमः ॐ वसुमनसे नमः ॐ सत्याय नमः ॐ सर्वपापहराय नमः ॐ ॐ ॐ सर्वपापहराय नमः ॐ हराय नमः ॐ अमृताय नमः शाश्वताय नमः शान्ताय नमः बाणहस्ताय नमः प्रतापदाय नमः कमण्डलधराय नमः ॐ धनिने नमः वेदाङ्गाय नमः वेदविदोगुणे नमः ॐ भ्राजिष्णाय नमः ॐ भ्राजनोक्त्रभोक्त्रे नमः ॐ भ्राजनाय भोक्त्रे नमः ॐ लोकनेत्रे नमः ॐ धनुर्धराय नमः ॐ इन्द्रियाय नमः ॐ महामायाय नमः ॐ सर्वावासाय नमः ॐ चतुष्पदाय नमः ॐ कालयोगिने नमः ॐ महानादाय नमः महोत्साहाय नमः ॐ महाबलाय नमः महाबुद्धये नमः महावीराय नमः भोजनाय नमः ॐ वरदराय नमः ॐ निशाकराय नमः ॐ प्रेताकारिणे नमः महाशक्तये नमः महादिते नमः ॐ रक्तेश्वराय नमः ॐ श्रीमते नमः दर्भहाराय नमः पदाङ्गदये नमः ॐ पदाङ्गदये नमः ॐ बहुरूपाय नमः ॐ महामायाय नमः नीलात्मने नमः निजोद्भवाय नमः ॐ ओजस्तेजोगिन्धराय नमः ॐ नर्तकाय नमः ॐ सर्पवाहनाय नमः ॐ नीतयोगङ्गाप्रियाय नमः ॐ नित्यप्रकाशात्मने नमः ॐ प्रतापाय नमः बन्धाय नमः सृष्टिकराय नमः मन्त्राय नमः सङ्ग्रामाय नमः ॐ सादरप्लवाय नमः ॐ युगाधिकृत युगर्ताय नमः ॐ गम्भीराय नमः भव्यवाहनाय नमः विष्टाय नमः विशिष्टाय नमः शिष्टेष्टाय नमः शरभाय नमः ॐ शरभादृशे नमः ॐ अपाञ्जलपान्धे नमः अधिष्ठानाय नमः विजयाय नमः ॐ जयकालविदे नमः ॐ प्रतिष्ठितप्रमाणज्ञाय नमः ॐ हिरण्यकवचाय नमः हरये नमः विमोचनाय नमः ॐ सुरगणाय नमः विवेकाशाय नमः गृहाश्रयाय नमः ब्रह्मरूपाय नमः विलोकमालिनाय नमः विदत्ते नमः ग्रहणाय नमः ग्रहाय नमः ॐ कर्णाय नमः कर्णात्मे। स्थापनाय नमः, ओम स्थानदाय नमः, ओम जगदाय नमः, ओम दुन्दुभाय नमः, ओम ललिताय नमः, ओम विश्वभवात्मने नमः, ओम वृषाकवाय नमः, ओम कृष्णाय नमः, ओम गृहपतये नमः, ओम कृष्णाय नमः, ओम प्रबुद्धाय नमः, ओम अनर्थनाशनाय नमः, ओम धर्मशत्रुवे नमः, ओम अक्षयाय नमः, ओम बृहदाय नमः, ओम वृक्षदाय नमः, ओम ब्रह्मगर्भाय नमः, ओम बृहद्गर्भाय नमः, ओम धर्मदेवे नमः, ओम धनाय नमः, ओम जगद्धरीशे नमः, ओम सोमाय नमः, ओम द्वाराय नमः, ओम दशराय नमः, ओम हिरण्यवर्णाय नमः, ओम ज्योतिषे नमः, ओम कुबेन्द्राय नमः, ओम दुराभाय नमः, ओम आरोग्याय नमः, ओम तपनाध्यक्षाय नमः, ओम श्रोत्राय नमः, ओम गजेश्वराय नमः, ओम ब्रह्मज्योतिषे नमः, ओम सुबद्धात्रे नमः, ओम ब्रह्मज्योतिषे नमः, ओम रत्नाय नमः, ओम माधवः मदामहाय नमः, ओम बालकृष्णे नमः, ओम मनस्विने नमः, ओम नागहारधरे नमः, ओम बृहस्याय नमः, ओम ब्रहाय नमः, ओम रस्याय नमः, ओम जातुर्णाय नमः, ओम प्राकाशाय नमः, पराश्रयाय नमः, ओम निरावरणज्ञानाय नमः, ओम विरञ्जाय नमः, ओम विश्वस्रोते नमः, ओम आकुभवे नमः, वृद्धाय नमः, त्रये नमः, ज्ञानवर्ते नमः, महायुषते नमः, लोकयोडाय नमः, ओम वीराय नमः, ओम चण्डायुध सत्यपराक्रमाय नमः, ओम व्याळकल्पाय नमः, ओम महाकल्पाय नमः, कल्पवृक्षाय नमः, गणाधराय नमः, अलङ्करिष्णवे नमः, ओम अचलाय नमः, ओम ज्योतिष्णवे नमः, ओम विक्रमोत्तमाय नमः, शवे नमः, ओम शतपदे नमः, ओम वेगगमनाय नमः, ओम सारथि शिभिसारथे नमः, ओम असंतृप्ताय नमः, ओम असंसृष्टाय नमः, ओम अतिथेय नमः, ओम शुक्लप्रभाते नमः, ओम पादवासनाय नमः, ओम वसिष्ठवक्राय नमः, ओम काव्यवाहनाय नमः, ओम प्रशस्ताय नमः, ओम विश्वभद्राय नमः, ओम जयाय नमः, ओम जराशनाय नमः, ओम लोके लोहिताक्षाय नमः, ओम द्रवभूते नमः, ओम जगत्पुष्पाय नमः, ओम नभोयोनये नमः, ओम सुप्रतीकाय नमः, ओम तमस्त्रये नमः, ओम तमिस्त्रये नमः, ओम निदघाय नमः, ओम तपनाय नमः, ओम मेघाय नमः, ओम पद्माय नमः, ओम परपुञ्जराय नमः, ओम परपुञ्जराय नमः, ओम सुधारण्याय नमः, ओम सुधारण्याय नमः, ओम सुनिष्पदाय नमः, ओम सुरभये नमः, शिरात्मकाय नमः, ओम वसन्ताय नमः, ओम माधवाय नमः, ओम ग्रीष्माय नमः, ओम नभस्याय नमः, ओम ऋजुवाहाय नमः, ओम मनसेपतये नमः, ओम अहङ्काराय नमः, क्षेत्रज्ञाय नमः, क्षेत्रपालकाय नमः, लवज्ञाय नमः, लवधेय नमः, भुगाय नमः, ओम विश्वकाराय नमः, ओम आधाराय नमः, ओम जयकराय नमः, ओम ज्येष्ठाय नमः, ओम निशेषसुप्रियाय नमः, ओम कैवल्याय नमः, ओम नर्तनवे नमः, ओम दाहाय नमः, ओम वामनाय नमः, ओम वरेन्द्राय नमः, ओम चामुण्डी जनकाय नमः, ओम चारवे नमः, ओम विश्वाक्षाय नमः, ओम लोक शल्यहृदय नमः, ओम चतुर्वेदाय नमः, ओम जलबाहवे नमः, जलाय नमः, जलप्रियाय नमः, आत्मयोगिने नमः, समायोगिने नमः, ओम समाम्नाय नमः, ओम तीर्थदेह शिवालयाय नमः, ओम वज्ररूपाय नमः, महारूपाय नमः, सर्वरूपाय नमः, चराचराय नमः, ओम न्याय निर्वाहकाय नमः, ओम न्यायाय नमः, न्यायगम्याय नमः, गन्धराय नमः, सहस्रमूर्धे नमः, देवेन्द्राय नमः, सहस्रप्रभुन्द्राय नमः, ओम मण्डाय नमः, रूपाय नमः, वृन्दाय नमः, लण्डनाय नमः, दान्ताय गुणोत्तमाय नमः, ओम गुणोत्तराय नमः, ओम धनाध्यक्षाय नमः, वेङ्कटाक्षाय नमः, नीलग्रीवाय नमः, मदापयाय नमः, सहस्रबाहवे नमः, ओम सर्वेशाय नमः, शरण्याय नमः, सर्वलोकदत्ते नमः, पद्मासनाय नमः, परज्योतिषे नमः, परापरम्पराय नमः, पद्मगर्भाय नमः, महागर्भाय नमः, विश्वगर्भाय नमः, चक्षणाय नमः, परापरज्ञाय नमः, वरदाय नमः, परेशाय नमः, ओम सुमहायुषे नमः, ओम देवासुरकवे नमः, ओम देवाय नमः, ओम देवानुसुकवे नमः, ओम तारकाय नमः, ओम देवासुर महामान्याय नमः, ओम देवासुर महाप्रणयाय नमः, ओम देवाय नमः, ओम देवर्षये नमः, ओम देवासुर वरप्रदाय नमः, ओम आत्मसंस्थिताय नमः, ओम विश्वेश्वराय नमः, वीरभद्राय नमः, वीरासुरजय नमः, ओम विरजय नमः, ओम वीरचूडामणये नमः, ओम नेत्रे नमः, ओम दीपानन्दाय नमः, ओम नदीधराय नमः, ओम अज्ञाधराय नमः, ओम आज्ञाधराय नमः, ओम त्रिशूलाङ्गाय नमः, ओम विशिष्टाय नमः, ओम शिवाश्रयाय नमः, ओम बालवृक्षाय नमः, ओम महाबलाय नमः, ओम दिग्माशव वरदाय नमः, ओम खगाय नमः, ओम अखिरामाय नमः, अभिरामाय नमः, ओम सुब्रह्मण्याय नमः, ओम सुब्रह्मण्याय नमः, ओम सुधाभये नमः, ओम माधवते नमः, ओम कौशलाय नमः, ओम भवते नमः, ओम रामाय नमः, ओम सर्वसौम्याय नमः, राडाक्षाय नमः, विश्वदेवसाराय नमः, ओम संसार चक्रहृदय नमः, ओम अमोघदण्डाय नमः, ओम मध्यस्थाय नमः, ओम हिरण्याय नमः, ब्रह्मोत्सवे नमः, ओम परमाद्याय नमः, ओम परमदाय नमः, ओम परमदाय नमः, ओम शङ्कराय नमः, ओम शौराय नमः, ओम व्याघ्रकायनाय नमः, ओम ऋषये नमः, ओम ऋषये नमः, ओम वन्द्याय नमः, वाचस्पतये नमः, अर्पतये नमः, रवये नमः, विलोचनाय नमः, स्कन्दाय नमः, शास्त्रे नमः, व्यवस्थाय नमः, अर्जुनाय नमः, युक्तये नमः, उन्नतयते नमः, शान्ताराय नमः, ओम पुरञ्जयाय नमः, ओम कैलासपतये नमः, ओम कुमाराय नमः, सवित्रे नमः, ओम सवित्रे नमः, ओम कारणयोजनाय नमः, विदत्तमाय नमः, वेदभयाय नमः, विश्वकर्माय नमः, निवारकाय नमः, नित्याय नमः, नियत कल्याणदाय नमः, ओम पुण्यश्रवणकीर्तनाय नमः, दर्शाय नमः, विश्ववाहाय नमः, देहाय नमः, दुःस्वप्नाशाय नमः, ओम उत्तराय नमः, ओम दुष्कृतिघ्ने नमः, ओम दुर्धर्षाय नमः, ओम दुस्सहाय नमः, अभयाय नमः, आराधय नमः, ओम भूर्भुवालक्ष्म्यै किरीटिने नमः, ओम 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 त्रिगुणाधीशाय नमः, ओम त्रिगुणाधीशाय नमः, ओम विश्वगोत्रे नमः, ओम विश्वहरे सुवीराय नमः, ओम वज्राङ्गदाय नमः, ओम जलकृते नमः, ओम जनजन्मदये नमः, ओम प्रीतिपदये नमः, ओम नीतिपदये नमः, ओम धृताय नमः, ओम वसिष्ठाय नमः, ओम कश्यपाय नमः, ओम भावे नमः, ओम भीमावीररुद्राय नमः, ओम प्रणवाय नमः, ओम सत्पथाचाराय नमः, ओम महाकायाय नमः, महादर्शाय नमः, ओम जन्मादिवाय नमः, ओम महावाहाय नमः, ओम सकाकभारकाय नमः, ओम तत्त्वाय नमः, तत्त्वविधेत्मकाय नमः, ओम। भूतये नमः ॐ भूतभूषणाय नमः ॐ ऋषिब्रह्माधिपाय नमः ॐ विष्णवे नमः ॐ जनौक्तिरात्ताय नमः ॐ यज्ञाय नमः ॐ यज्ञपतये नमः ॐ यज्ञे नमः ॐ यज्ञान्ताय नमः ॐ मोहविक्रमाय नमः ॐ महेन्द्राय नमः ॐ जभ्राय नमः ॐ सेवने नमः ॐ यज्ञाङ्गाय नमः यज्ञवाहनाय नमः ॐ पञ्चब्रह्म समुत्पतये नमः ॐ विश्वेशाय नमः ॐ विरोधनाय नमः ॐ विमलोदयाय नमः ॐ आत्मयोनये नमः ॐ अनाद्यकाय नमः अनाद्यङ्काय नमः ॐ षट्त्रिंशाय नमः ॐ सस्तलोककृते नमः ॐ गायत्रीवल्लभाय नमः ॐ रामशवे नमः ॐ विश्वावासाय नमः ॐ प्रभाकराय नमः ॐ शिशवे नमः ॐ भृङ्गिरेटये नमः ॐ सम्राज्ञे नमः ॐ सम्राज्ञे नमः ॐ सुषेणाय नमः ॐ सुरशत्रुघ्ने नमः ॐ वेयाय नमः ॐ अष्टविदृशवराय नमः ॐ मुकुन्दाय नमः ॐ विगतज्वराय नमः ॐ सैञ्ज्योतिषे नमः ॐ हृज्योतिषे नमः ॐ आत्मज्योतिषे नमः ॐ वसुन्धराय नमः ॐ पिङ्गलाक्षाय नमः ॐ कमलश्रमश्रुणे नमः ॐ शास्त्रनेत्राय नमः ॐ हरीतरवे नमः ॐ ज्ञाननेत्राय नमः ॐ ज्ञानस्कन्दाय नमः महाज्ञान्य नमः वीरोत्पत्तये नमः ॐ उपप्लविने नमः ॐ भक्ताय नमः ॐ वसुदे नमः ॐ आदित्याय नमः ॐ योगाचाराय नमः ॐ बृहस्पतये नमः ॐ उक्षातकीर्तये नमः ॐ उद्योगिने नमः ॐ सद्योगिने नमः ॐ सदसन्वयाय नमः ॐ नक्षत्रवाण्य नमः ॐ नकेशाय नमः ॐ स्वाधिष्ठानषडाश्रयाय नमः ॐ पवित्रबाणाय नमः ॐ पापाय नमः ॐ मणिपुराय नमः ॐ भगवते नमः ॐ हृत्पुण्डरीकाक्षाय नमः ॐ ध्यासीनाय नमः ॐ शुक्राय नमः ॐ शक्रासेनाय नमः ॐ दैत्याय नमः ॐ दैव्याय नमः ॐ देवासुरमहेश्वराय नमः ॐ सर्वदेवमयाय नमः ॐ अचित्याय नमः ॐ देवात्मने नमः ॐ आत्मनि सम्भवे नमः ॐ ईशाय नमः ॐ ईशाय नमः ॐ मनीषाय नमः ॐ सुरव्याघ्राय नमः ॐ देवसिंहाय नमः ॐ दिवाकराय नमः ॐ ध्याग्रचराय नमः ॐ श्रेष्ठाय नमः ॐ सर्वदेवोत्तमाय नमः ॐ शिवध्यानरताय नमः ॐ श्रीपदे नमः ॐ शिवदे नमः पार्वतीप्रियाय नमः भद्रास्ताय नमः सुनिष्किम्पने नमः ॐ नारसिंहपादनाय नमः ॐ ब्रह्मचारिणे नमः ॐ लोकचारिणे नमः ॐ धर्मचारिणे नमः ॐ गणाधिपाय नमः ॐ नन्दिने नमः नन्दीश्वराय नमः नग्नाय नमः ॐ नग्नव्रतधराय नमः श्रिये नमः ॐ गङ्गाध्यक्षाय नमः सुराध्यक्षाय नमः युगाध्यक्षाय नमः योगाय नमः ॐ शोषाय नमः ॐ स्वर्गदाय नमः ॐ स्वर्गाय नमः ॐ सर्वाय नमः ॐ सुराय नमः ॐ समरमयास्वनाय नमः ॐ बीजाध्यक्षाय नमः ॐ बीजोक्तरे नमः ॐ धर्मकृते नमः ॐ धर्मवर्धनाय नमः ॐ दम्भाय नमः ॐ ब्रह्माय नमः ॐ महादम्भाय नमः ॐ सर्वभूताय नमः ॐ परेश्वराय नमः ॐ श्मशाननिलयाय नमः श्मशाननिलयाय त्यज्याय नमः ॐ वेदवे नमः ॐ अप्रतिमाकृतये नमः ॐ लोकान्तकाय नमः ॐ स्फुटलोकाय नमः ॐ त्र्यम्बकाय नमः ॐ भक्तवत्सलाय नमः ॐ अन्धकारवे नमः ॐ मखद्विजये नमः ॐ विष्णुगन्धपादकाय नमः ॐ वेदभजाक्षाय नमः ॐ गणाय नमः दक्षाय नमः ॐ पुरुषदन्तहृदय नमः ॐ भूषिते नमः कटवशे नमः ॐ सकलाय नमः निष्कलाय नमः नगाय नमः आधाराय नमः नगराधराय नमः पाण्डुरङ्गाय नमः उडाय माण्डाय नमः पूर्णयीपरैत्रे नमः ॐ पुण्याय नमः नागराय नमः लोचराय नमः दामप्रियाय नमः ॐ पुण्यकीर्तये नमः ॐ अनामयाय नमः ॐ मनोजवाय नमः ॐ मनोजवाय नमः तीर्थरागतीर्थकराय नमः ॐ जटाय नमः ॐ जटेश्वराय नमः ॐ जीवितान्तकाय नमः ॐ अनन्ताय नमः ॐ वसुरेतसे नमः ॐ सुप्रदाय नमः ॐ सत्कृतये नमः ॐ कृतये नमः शान्ताय नमः काकण्ठाय नमः कलाधराय नमः वामदेवाय नमः महाकालाय नमः बुधये नमः सत्यनारायणाय नमः ॐ चन्द्र जीवराय नमः शास्त्रे नमः रौढाय नमः राजवाय नमः रघुन्द्राय नमः रघुनाथाय नमः कृतज्ञाय नमः केतुभूषणाय नमः अनामयाय नमः अक्षराय नमः शान्ताय नमः सर्वशास्त्रभृताम्बराय नमः तेजोमयाय नमः त्रिपुराय नमः लोकमायाय नमः अरवे नमः श्रीसुताय नमः प्रसन्नात्माय नमः दुष्टाय नमः जलक्रमाय नमः ज्योतिर्मयाय नमः निराकाराय नमः जगन्नाथाय नमः वीरेश्वराय नमः तुम्बवीणा महाशोकाय नमः शोकाय नमः शोकनाशाय नमः त्रिलोकेशाय नमः त्रिलोकात्मने नमः शुद्धाशुद्धये नमः शुद्धाय शुद्धये नमः ॐ अध्यक्षाय नमः ॐ अधोक्षराय नमः ॐ अव्यक्तलक्षणाय नमः विक्ताय नमः विक्ताय नमः विश्रान्तये नमः परशीलाय नमः वरुणाय नमः ॐ सद्यो नभोद्यमाय नमः ॐ भोगम्याय नमः मायामायाय नमः ब्रह्मविष्णुपालाय नमः ॐ ब्रह्मविष्णुप्रजापालाय नमः ॐ हंसाय नमः ॐ सौम्याय नमः नष्टे नमः धात्रे नमः धात्रे नमः नष्टे नमः ॐ षष्ठाय नमः ॐ दर्भुजाय नमः ॐ कैवल्यशिखाय नमः ॐ सर्वव्याधिने नमः ॐ श्यामदये नमः हिरण्यगर्भाय नमः गणाय नमः वृषाय नमः पूर्वजाय पित्रे नमः ॐ भूतालयाय नमः भूताय नमः भूताय नमः भुवनेश्वराय नमः संयोगाय नमः लोकरुद्रेश्वराय नमः ब्रह्मण्याय नमः ब्राह्मणप्रियाय नमः देवप्रियाय नमः ॐ देवादिदेवाय नमः दैवज्ञाय नमः दैव चिन्तकाय नमः ॐ शामोक्षाय नमः विलोकनाक्षाय नमः वृषदाय नमः ॐ वृषवर्धनाय नमः नर्मदाय नमः अहङ्काराय नमः निरोधाय नमः निरुपद्रवाय नमः नर्पघ्ने नमः ॐ दर्पदाय नमः दृप्ताय नमः ॐ सर्वर्तुपरिवर्ताय नमः ॐ सप्तजिह्वाय नमः ॐ सहस्राक्षाय नमः ॐ सिद्धाय मूर्तये नमः ॐ दक्षिणाय नमः ॐ भवभृत्यभवात्साराय नमः ॐ सुप्रभाय नमः ॐ भ्रातराजाय नमः वर्धाय नमः अर्धाय नमः महाघोषाय नमः ॐ परकारकवृन्दाय नमः ॐ निष्कङ्गाय नमः ॐ। निष्कण्ठाय नमः ॐ कृतान्ताय नमः ॐ निर्ज्याय नमः ॐ निर्व्याधाय नमः ॐ व्याधवर्धनाय नमः सत्यवते नमः सात्विकाय नमः मुख्याय नमः कीर्तिस्तम्भाय नमः ॐ कृतात्माय नमः अकम्पने नमः अकम्पिताय नमः ॐ गुणाग्रहिणे नमः ॐ नैकर्मया कर्मकृते नमः ॐ श्रीवल्लभाय शिवाम्भाय नमः ॐ शान्ताय भद्राय नमः ॐ संसाय नमः ॐ भूषणाय नमः ॐ भूतकृते नमः ॐ भूतये भूताय नमः ॐ भूतवाहनाय नमः अकायाय नमः ॐ भक्तकायस्थाय नमः ॐ काव्याने नमः महाप्रभवे नमः सत्यव्रताय नमः महात्यागाय नमः ॐ निष्ठाशान्ति तरणाय नमः ॐ परार्थवृत्तये नमः ॐ वरदाय नमः ॐ युक्त श्रुद्धाकराय नमः ॐ अनिर्वण्णाय नमः ॐ गुणग्राहिणे नमः ॐ निष्कलङ्काय नमः ॐ कलङ्काय नमः ॐ अनन्तक्षणे नमः ॐ स्वभावप्रदराय नमः मध्यस्थाय नमः लग्नाय नमः ग्राहाय नमः कल्याणाय नमः वचने नमः योगिने नमः विघ्ने नमः मुटिने नमः कुण्डलिने नमः विकल्ने नमः वचने नमः घटिने नमः वाङ्गे नमः संसारसारदे नमः पृथ्व्याय नमः सर्वजितेसिंहाय नमः तेजराशे नमः महामणे नमः ॐ असङ्ख्ययाय नमः प्रयात्मने नमः वीर्यवते नमः ॐ कार्यकोविदाय नमः वेद्याय नमः वैद्याय नमः ॐ वियद्गोत्रे नमः ॐ सस्तावर्णेश्वराय नमः आत्माय नमः गणेशाय नमः भराय नमः प्रियदर्शनाय नमः श्रेषाय नमः शरणशर्मणे नमः ॐ सर्वदेवाय नमः ॐ पताङ्गतये नमः ॐ काक्षपाय नमः ॐ कामक्षाय नमः ॐ कलङ्काराय नमः ॐ कुण्डिने कुमाश्रय नमः ॐ हेश्वराय नमः महाभद्राय नमः ॐ निष्कङ्काय नमः ॐ विंशत्काय नमः ॐ द्युतमते ॐ द्युमानाय नमः ॐ गणाय नमः धन्याय नमः सुधाय नमः सुधाधराय नमः ॐ लौटाय नमः समृद्धाय नमः शत्रुणे नमः व्यूहरस्काय नमः महाभुजाय नमः योग एकज्योतिषे नमः ॐ निरन्तराय नमः ॐ नारायणप्रियाय नमः निर्लेपाय नमः ॐ स्फुलिङ्गाय नमः निर्वग्र्याय नमः ॐ अव्यग्रासनाय नमः ॐ स्तव्याय नमः ॐ स्तव्युञ्जाय नमः ॐ स्तोत्रे नमः ॐ व्यक्तमूर्तये नमः ॐ व्याप्तमूर्तये नमः ॐ अनाग्राय नमः ॐ निर्द्वन्द्योपदोषाय नमः ॐ विद्याकाशय नमः ॐ अकृत्रिमाय नमः ॐ भ्रातदृष्टये नमः ॐ अक्षुद्राय नमः ॐ क्षुद्रघ्ने नमः ॐ नित्यनन्दनाय नमः ॐ द्रव्याय नमः ॐ क्रव्याय नमः ॐ धात्रीशाय नमः ॐ शाकल्याय शर्वरीपतये नमः ॐ परमार्थकराय नमः ॐ व्यापने नमः ॐ शुचये नमः आश्रितवत्सलाय नमः रसाय नमः रसज्ञाय नमः सौरज्ञाय नमः सर्वसदाम्बलाय नमः ॐ भवाय देवाय नमः ॐ शर्वाय देवाय नमः ॐ ईशानाय देवाय नमः ॐ पशुपतये देवाय नमः ॐ रुद्राय देवाय नमः ॐ उग्राय देवाय नमः ॐ भीमाय देवाय नमः ॐ ॐ ॐ निधनपतये नमः। ॐ भवाय नमः। ॐ नमस्ते रुद्रमन्यवे मन्यवा उतो उतो ते उतो इतो क इषावे नमः नम इति नमः बाहुभ्यामुत बाहुभ्यामिति बाहुभ्याम् उत ते नमः नम इति नमः या ते रुद्रशिवा शिवा तनोः तनोरघोरा अघोरापाकाशिनी अपापकाशिनीत्यपापकाशिनी तया नः नस्तन्वा शन्तामया शन्तामया गिरीशन्ता शन्तामयेति शन्तामया गिरीशन्ताभि गिरीशन्तेति गिरीशन्ता अभिचाकशीः चाकशीः चाकशीः यामिषुम् इषुम् गिरिशन्त गिरिशन्त हस्ते गिरिशन्तेति गिरीशन्त हस्ते बिभर्षि बिभर्ष्यस्तावे अस्ताव इत्यस्तावे शिवां गिरित्र गिरित्रतां गिरित्रेति गिरित्र तां कुरु कुरु मा हिंसीः हिंसीः पुरुषं पुरुषं जगाद जगदिति जगाद शिवेन वचसा वचसा त्वा गिरीशा यदिशाच्छा। विरिषति अच्छावदांसि वदामसि वदामसि यथा नः सर्वं सर्वमिद् इज्जगाद जगादयक्ष्मम् अयक्ष्मां सुमनाः सुमना असाद सुमना इति सुमनाः असदित्यसाद अध्यावोचत् अवोचदधिवक्ता अधिवक्ता प्राथमः अधिवक्तेत्याधिवक्ता समो दैव्याः दैव्यो भिषक् भिषगिति भिषक् अहीग्श्च सर्वान् सर्वान् जम्भयन् जम्भयन् सर्वाः सर्वाश्च यातुधान्याः यातुधान्योऽधराशीः यातुधान्य इति यातु धान्याः अधराचीः परा परा सुव सुवेति सुव असौ यः यस्ताम्रः ताम्रो अरुणः अरुण उत उत बभ्रुः बभ्रुः सुमङ्गलाः सुमङ्गल इति सुमङ्गलाः ये च एतं ये च चैनं येनां रुद्राः रुद्रा अभिताः अभितो दिक्षु दिक्षु श्रुताः श्रुताः सहस्रशः सहस्रशो वा सहस्रश इति सहस्राक्षः अवेषाम् येषां क्रीडाः क्रीडा ईमहे ईमह इति ईमहे असौ यः योऽवसर्पाति अवसर्पाति नीलग्रीवः अवसर्पतीत्यावसर्पाति नीलग्रीवो विलोहितः नीलग्रीव इति नीलग्रीवः विलोहित इति विलोहितः उतैनं येन गोपाः गोपाः अदृश्यन् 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 उदहार्याः उदहार्यः सः उदहार्य इत्युदहार्याः सदृष्टः दृष्टो मृडयाति मृडयाति नः नैति नः नमोऽस्तु अस्तु नीलग्रीवाय नीलग्रीवाय सहस्राक्षाय नीलग्रीवायेति नीलग्रीवाय सहस्राक्षाय मीढुषे सहस्राक्षायेति सहस्राक्षाय मीढुष इति मीढुषे अथो ये अथो इत्यथो ये अस्य अस्य सत्त्वानः सत्त्वानोऽहम् अहं तेभ्यः तेभ्यो करम् अकरं नमः नम इति नमः प्रमुञ्च मुञ्च धन्वानः धन्वानस्त्वं त्वमुभयोः उभयोराज्ञोः आज्ञो ज्यामिति ज्यां याश्च ते ते हस्ते हस्त इषावः परा पराताः भागवः भगवो वप भगव इति भगवः वपेति वप विज्यं धनुः विज्यमिति बीज्यं धनुः कपर्दिनः कपर्दिनो विशल्यः विशल्यो बाणावान् विशल्य इति विशल्यः बाणावान् उत बाणावानिति बाणावान् उतेत्युत अनेषन्नस्य अस्य याः या इषावः इषाव आभुः आभुरस्य अस्य निषङ्गधिः निषङ्गधिरिति निषङ्गधिः परीते ते धन्वानः धन्वानो हेतिः हेतिरस्मान् अस्मान् मृणक्तु मृणक्तु विश्वतः विश्वत इति विश्वतः अथो यः अथो इत्यथो य इषुभिः इषुभिस्तव इषुभिरीषुभिः तवारे आरे अस्मद् अस्मन्नि धेहि धेहि तं तमिति तं या ते ते हेतिः एतन्मीढुष्टम मीढुष्टमहस्ते मीढुष्टमेति मीढुष्टम हस्ते बभूव बभूव ते ते धनुः धनुरिति धनुः तयास्मान् अस्मान् विश्वतः विश्वतस्त्वं त्वमयक्ष्मया अयक्ष्मया परि परिभुजा भुजेति भुजा अमरत्य धनुः अमरत्येत्यावाक्तत्या धनुष्ट्वं त्वां सहस्राक्ष सहस्राक्ष शुते सहस्राक्षेति सहस्राक्ष शते शतैति शता इषुधे निशीर्य शल्यानां निशीर्येति निशीर्य शल्यानां मुखाः मुखाः शिवः शिवो नः नः सुमनाः सुमना भव सुमना इति सुमनाः भवेति भव मनसे आयुधाय आयुधाय अनाहताय अनाहताय धृष्णवे। धृष्टाय धृष्टवैति धृष्टवे उपाभ्यामुत उदते ते नमः नमो बाहुभ्यां बाहुभ्यां नव बाहुभ्यामिति बाहुभ्याम् अवधन्वाने धन्वाने धन्वाने मानाः नो महान्तम् महान्तामुत उतम मानाः नौक्षन्धकम् अर्धकं मानाः नौक्षन्तम् उक्षन्तमुत उतम मानाः नौक्षितम् उक्षितमित्यक्षितम् मानाः नो बहिः बहिर्पितरम् पितरं मा मोद उत मातरम् मातरं मा मानाः न प्रियाः प्रियास्तन्वाः अन्वो रुद्र रुद्रैरिषः ईर्ष इति ईर्षः लोके तनये तनय आयुषि आयुषि गोषु गोष्वश्वेषु अश्वेषु ऋष इति ऋषः इति रुद्रा वीरान् रुद्रभामिनः भामिनो बहिः बहिरविश्वन्तः अविष्णुन्तः सदम् सदमित् स्थित्वा हवामहे हवामह इति हवामहे हिरण्यवाहवे सेनान्ये हिरण्यवाहवे हिरण्यवाहवे सेनान्ये दिशां सेनान्ये इति सेनान्ये दिशां च पदाये पदाये नमः नमो नमः नमो वृक्षेभ्यः वृक्षेभ्यो हरिकेशेभ्यः हरिकेशेभ्यः पशूनां हरिकेशेभ्य इति हरिकेशेभ्यः पशूनां षष्मिञ्जाराय षष्मिञ्जाराय कृषीमते कृषीमते पथीनां कृषीमते कृषीमते पथीनाभ्य हरिकेशाय हरिकेशायोपवीतिने हरिकेशायेति हरिकेशाय उपवीतिने पुष्टानाम् उपवीतन इत्युपवीतिने पुष्टानाम् अभृषाय अभृषाय व्याधिने आव्याधिनेन्नानाम् आव्याधिन इत्या व्याधिने अन्नानां भवस्य भवस्य हेत्यै हेत्यै जगाता जगाताग्नो रुद्राय रुद्रायातारिणे आततारिणे क्षेत्राणाम् आततारिण इत्याततारिणे क्षेत्राणाभ्य सुताय सुताय हन्त्यै अहन्त्यै वनानां वनानाभ्य रोहिताय रोहिताय स्थपदाय स्थपदाय वृक्षाणां वृक्षाणां भुवन्तये भुवन्तये वारिवस्कृताय वारिवस्कृताय औषाधीनां वारिवः कृतायेति वारिवः कृताय ओषाधीनां मन्त्रिणे मन्त्रिणे वाणिजाय वाणिजाय वृक्षाणां पक्षाणाम् उच्चैर्घोषाय उच्चैर्घोषाय उच्चैर्घोषायेत्युच्चैः घोषाय आक्रन्दयते पत्नीनाम् आक्रन्दयते इत्याक्रन्दयते पत्नीनां कृत्स्नायताय कृत्स्नायताय धावते कृत्स्नायतायेति कृत्स्नायताय धावते सत्त्वानां सत्त्वानां सहामानाय सहामानाय निर्व्याधिने निर्व्याधिनां व्याधिनीनां निर्व्याधिन इति निर्व्याधिने आव्याधिनीनां कुभाय आव्याधिनीनां व्याधिनीनां कुभाय शङ्किणे शङ्किणे स्तेनानां स्तेनानां निचेरवे निचेरवे परिसराय निचेरव इति निचेरवे परिसरायारण्यानां परिसरायेति परिचराय अरण्यानां पञ्चादे पञ्चादे परिपञ्चादे परिपञ्चादे स्थायूनां परिपञ्चाद इति परिपञ्चादे स्थायूनां निषङ्गिणे निषङ्गिणा इषुधृमते इषुधृमते तस्काराणाम् इषुधृमत इषुधृमते तस्काराणां तस्रकायिभ्यः सकायिभ्यो त्रिधाकोसुभ्यः सकायिभ्य इति सकायिभ्यः त्रिधाकोसुभ्यः मुष्णताम् दिगाकोसुभ्य इति दिगाकोसुभ्यः मुष्णतामासिमद्भ्यः असिमद्भ्यो नक्तम् असिमद्भ्य इत्यासिमद्भ्यः नक्तं चरद्भ्यः चरद्भ्यो विवृतानां चरद्भ्य इति चरादोभ्यः विवृतानामिति विवृतानां उष्णीषे विरचाय विरचाय विरचानां गिरिचरायते गिरिचराय वृक्षाणां वृक्षाणां शमभ्यः विषमभ्यो विषमभ्यः। धन्वायुभ्यैते शततेभ्यः धन्वायुभ्यश्च धन्वायुभ्यैते धन्वायुभ्यः शवः आतन्वानेभ्यः आतन्वानेभ्यः प्रतिदधानेभ्यः आतन्वानेभ्यैत्यातन्वानेभ्यः आतन्वानेभ्यैत्यातन्वानेभ्यः प्रतिदधानेभ्यः आयुच्छद्भ्यः प्रतिदधानेभ्यैव प्रतिदधानेभ्यः आयुच्छद्भ्योऽस्यभ्यः आयुच्छद्भ्यैत्यायुच्छादोभ्यः अस्यभ्यो विदुभ्यः अस्यभ्यैत्युत्यादोभ्यः अस्यभ्यो विसृजभ्यः अस्यभ्यैत्यस्यादोभ्यः विसृजभ्यो विद्यभ्यः विसृजभ्यैत्य विसृजभ्यः विद्यभ्यः पवभ्यः विद्यभ्यैति विद्यादोभ्यः स्वपभ्यो जाग्रद्भ्यः पवभ्यैतस्वपदोभ्यः जाग्रद्भ्यः शयानेभ्यः जाग्रद्भ्यैति जाग्रादोभ्यः शयानेभ्यः आसीनेभ्यः आसीनेभ्यस्तिष्ठभ्यः तिष्ठभ्यो तावद्भ्यः तिष्ठभ्यैति तिष्ठादोभ्यः तावद्भ्यो सवाभ्यः तावद्भ्यैति तावादोभ्यः सवाभ्यः सवापादिभ्यः सवापादिभ्यो श्वेभ्यः अश्वापादिभ्यैति सवापादिभ्यः अश्वेभ्यो अश्वेभ्योऽश्वापदिभ्यः अश्वापदिभ्यः व्याधिनीभ्यः अश्वापदिभ्यैत्यश्वापदिभ्यः आव्याधिनीभ्यो विध्यन्तीभ्यः आव्याधिनीभ्यैत्या व्याधिनीभ्यः विध्यन्तीभ्यो प्राणाभ्यः विध्यन्तीभ्यैति विध्यन्तीभ्यः पुराणाभ्यस्त्रोहदेभ्यः त्रोहदेभ्यो गणेभ्यः गणेभ्यो गणपादिभ्यः गणपादिभ्यो गणपादेभ्यः गणपादिभ्यैति गणपादिभ्यः प्रातेभ्यो प्रातापदिभ्यः प्रातापदिभ्यो वृत्सेभ्यः प्रातापदिभ्यैति प्रातापदिभ्यः वृत्सेभ्यो वृत्सापदिभ्यः वृत्सापदिभ्यो विरूपेभ्यः वृत्सापदिभ्यैति वृत्सापदिभ्यः विरूपेभ्यो विश्वरूपेभ्यः विरूपेभ्यैति विरूपेभ्यः विश्वरूपेभ्यः सेनाभ्यः विश्वरूपेभ्यैति विश्वरूपेभ्यः सेनाभ्यः सेनानिभ्यः सेनानिभ्यो अतिभ्यः सेनानिभ्यैः सेनानीभ्यः रथिभ्यो रथेभ्यः रथिभ्यैति रथेभ्यः रथेभ्यः क्षतृभ्यः क्षतृभ्यः सङ्ग्रहीतृभ्यः क्षतृभ्यैः क्षतृभ्यः सङ्ग्रहीतृभ्यः महभ्यः सङ्ग्रहीतृभ्यैः सङ्ग्रहीतृभ्यः महभ्यो भगेभ्यः महद्भ्यैति महदेभ्यः अर्भगेभ्यैत्यर्भागेभ्यः दक्षभ्याधकारेभ्यः दक्षभ्यैः दक्षाभ्यः रथकारेभ्यः कुलालेभ्यः रथकारेभ्यैर्धाकारेभ्यः कुलालेभ्यः कर्मारेभ्यः कर्मारेभ्यो निषादेभ्यः निषादेभ्यः पुण्यष्टेभ्यः निषादेभ्यैति निषादेभ्यः पुण्यष्टेभ्यः श्वनिभ्यः श्वनिभ्यो मृगैभ्यः श्वनिभ्यैति श्वनीभ्यः मृगैभ्यः श्वभ्यः मृगैभ्यैति मृगयोभ्यः श्वभ्यः श्वबादिभ्यः श्वभ्यैति श्वाभ्यः श्वादिभ्यो भवाय श्वादिभ्यैति श्वादिभ्यः भवाय रुद्राय रुद्राय शर्वाय शर्वाय पशुपताय पशुपताय नीलग्रीवाय पशुपताय इति पशुपताय नीलग्रीवाय श्रीगन्धाय नीलग्रीवाय नीलाग्रीवाय श्रीगन्धाय कपर्दिने श्रीगन्धाय श्रीगन्धाय कपर्दिने व्युक्तकेशाय व्युक्तकेशाय सहस्राक्षाय व्युक्तकेशाय व्युक्ताकेशाय सहस्राक्षाय शतधन्वने सहस्राक्षाय सहस्राक्षाय शतधन्वने गिरिशयाय शतधन्वन इति शतधन्वने गिरिशयाय शिवविष्टाय शिवविषयाय इति गिरीशयाय शिवविष्टाय मेहुष्टामाय शिवविष्टाय इति शिवविष्टाय मेहुष्टामाय यशोमते मेहुष्टामायेति मेहुष्टामाय यशोमते ह्रस्वाय यशोमते यशोमते ह्रस्वाय वामनाय वामनाय बृहते बृहते वर्षीयसे वर्षीयसे वृद्धाय वृद्धाय समृधे समृधे क्रियाय समृधे सामृधे अग्र्याय प्रथमाय प्रथमाय आशवे आशवे जराय अजराय शीघ्र्याय शीघ्र्याय शीघ्राय शीघ्रायोन्याय ऊर्ण्याय संज्ञाय अवसंज्ञाय नाधेयाय अवसंज्ञायेत्यावासंज्ञाय नाधेयाय द्वीप्याय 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 ज्येष्ठाय कनिष्ठाय कनिष्ठाय पूर्वजाय पूर्वजाय अपरजाय पूर्वजायेति पूर्वाजाय अपरजाय मध्यमाय अपरजायेत्यापराजाय मध्यमाय मध्यमाय उपकल्भाय उपकल्भाय च उपकल्भाय जघन्याय उपकल्भायेत्यापकल्भाय जघन्याय बुद्ध्याय। प्रतिसर्याय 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 याम्याय क्षेम्याय क्षेम्याय श्लोक्याय श्लोक्याय अवसान्याय अवसान्यायोर्न्याय अवसान्यायेत्यवसान्याय कुर्वर्याय खल्याय खल्याय अन्याय अन्याय कक्ष्याय कक्ष्याय श्रवाय श्रवाय प्रतिश्रवाय प्रतिश्रवाय आशिषेणाय प्रतिश्रवायेति प्रतिश्रवाय आशिषेणाय आशासाय आशुसेनायेत्याशुसेनाय आशुराधाय आशुराय आशुराधायेत्याशुराधाय शूराय अभेदिने अभेदिने बिल्विने अभेदिनैत्य अभेदिने बिल्विने वचने वचने वर्मिणे वर्मिणे वरुधिने वरुधिने श्रुताय श्रुताय श्रुतसेनाय श्रुतसेनाय दुन्दुभ्याय श्रुतसेनाय श्रुतासेनाय दुन्दुभ्याय आहरण्याय आहरण्याय धृष्णवे आहरण्यायेत्य अनन्याय धृष्णवे प्रमशाय प्रमशाय निषङ्गिने प्रमशायेति प्रामशाय निषङ्गिनाय शुद्धमदे शुद्धमदे तीक्ष्णेशावे शुद्धमदे शुद्धीमदे तीक्ष्णेशायुधने तीक्ष्णेशावैति तीक्ष्णायुधने आयुधने स्वायुधाय स्वायुधाय सुधन्वाने स्वायुधायेति सु आयुधाय सुधन्वानैति सुधन्वाने श्रुत्याय पथ्याय पथ्याय काट्याय काट्याय नीप्याय नीप्याय कुल्याय कुल्याय सरस्याय सरस्याय नादेयाय नादेयाय वैशन्ताय वैशन्ताय कूप्याय कूप्याय वट्याय अवट्यायेन्द्रियाय इन्द्रियाय तप्याय आतप्याय मेघ्याय आतप्यायेत्यातप्याय मेघ्याय विद्युत्याय विद्युत्याय वर्ष्याय विद्युत्यायेति विद्युत्याय वर्ष्याय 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 वाद्याय वाद्याय रेष्म्याय रेष्म्याय वास्तव्याय वास्तव्याय वास्तुपाय वास्तुपाय सोमाय वास्तुपायेति वास्तुपाय सोमाय रुद्राय रुद्राय ताम्राय ताम्राय अरुणाय अरुणाय शङ्करे शङ्करे पशुपताय शङ्करैति शङ्करे पशुपताय उग्राय पशुपताय इति पशुपताय उग्राय भीमाय भीमाय अग्रेवधाय अग्रेवधाय दूरेवधाय अग्रेवधायेत्यग्रेवधाय दूरेवधाय हन्त्रे दूरेवधायेति दूरेवधाय हन्त्रे हनीयसे हनीयसे वृक्षेभ्यः वृक्षेभ्यो हरिकेशेभ्यः हरिकेशेभ्यः साराय हरिकेशेभ्य इति हरिकेशेभ्यः ताराय शम्भवे शम्भवे मयोभवे शम्भवैति शम्भवे मयोभवे शङ्कराय मयोभवैति मयः भवे शङ्कराय मयस्कराय शङ्करायेति शङ्कराय मयस्कराय शिवाय मयःकरायेति मयः कराय शिवाय शिवताराय शिवतारायेति शिवाताराय वार्याय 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 प्रतराणाय प्रतराणायोत्तराणाय प्रतराणायेति प्रातराणाय उत्तराणाय तीर्थ्याय उत्तराणाय तीर्थ्याय कूल्याय कूल्याय षष्ट्याय षष्ट्याय फेन्याय फेन्याय सिकत्याय सिकत्याय प्रवाप्याय प्रवाप्याय कीयुशिराय प्रवाप्यायेति प्रवाप्याय कीयुशिराय क्षीणाय क्षीणाय कपर्दिने कपर्दिने पुलस्तिने पुलस्तिनाय हिरण्याय हिरण्याय प्रवत्स्याय प्रवत्स्याय प्रज्याय प्रवत्स्यायेति प्रावत्स्याय प्रज्याय गोष्ठ्याय गोष्ठ्याय कल्ह्याय गोष्ठ्यायेति गोष्ठ्याय कल्ह्याय गेह्याय गेह्याय हृद्याय हृद्याय निवेष्ट्याय निवेष्ट्याय काट्याय निवेष्ट्यायेति निवेष्ट्याय काट्याय कक्वरेष्ठाय कक्वरेष्ठाय शुष्याय कक्वरेष्ठायेति कक्वरेष्ठाय शुष्याय हरित्याय हरित्याय माघोसव्याय माघोसव्याय रजस्याय रजस्याय लोक्याय लोक्याय लक्ष्याय लक्ष्यायोर्व्याय ऊर्व्याय सूर्याय सूर्याय पर्णाय सूर्याय सूर्याय पर्णाय पर्णशुराय पर्णशुराय उग्रमाणाय पर्णशुरायेति पर्णाशुराय उग्रमाणाय अभिघ्नते उद्घ्रमाणायेत्युद्घ्रमाणाय अभिघ्नते। अभिघ्नदाखिदते अभिघ्नदैत्याभिघ्नते आखिदते प्रखिदते आखिददैत्याखिदते प्रखिदते शतभ्यः प्रखिदतैः प्राखिदते शतभ्यो शतभ्यः शतभ्यैते शतभ्यः धनस्कृभ्यश्च धनकृभ्यैते धनकृतेभ्यः च वः किरिकेभ्यः किरिकेभ्यो देवानां देवानां हृदयेभ्यः हृदयेभ्यो विचिन्वत्येभ्यः विचिन्वत्येभ्यो विचिन्वत्येभ्यः विचिन्वत्येभ्यैते वीक्षिणत्येभ्यः वीक्षिणत्येभ्यः आनर्हतेभ्यः वीक्षिणत्येभ्यैते वीक्षिणत्येभ्यः आनर्हतेभ्यैत्यानिहतेभ्यः द्रावेन्धासः अन्धासस्पदे पदे दरिद्र दरिद्र नीलारोहित नीलारोहिते नीलारोहित आसां प्रजानां प्रजानामेषां प्रजानामिति प्रजानां येषां पशूनां पशूनां मा माधेः धेर्वा मोरोग मोरितिमो नो नो मोच मोरितिमो चनः न किं किञ्चन चनामामद् आममित्याममद् इमा रुद्राय रुद्राय नमसे नमसे कवर्दिने कवर्दिने क्षेत्रैराय क्षेत्रीराय प्र क्षेत्रीराय क्षेत्रीराय प्रभारामहे भरामहे मतेः मतेर्ते मतेः यथाशं शमसात् अस विमदे विमदे चतुष्पदे विमदैः द्विपदे चतुष्पदे विश्वं चतुःपदे चतुः पदे विश्वं पुष्टं पुष्टं ग्रामे ग्रामे अस्मिन् अस्मिन्नानाधुरम् अनाधुरमित्यानाधुरं याते ते रुद्र रुद्र शिव शिव धनोः धनः शिव शिव विश्वाः विश्वाः भेषजि भेषजीति भेषजि शिव रथस्य रथस्य भेषजि भेषजि तया तया नः नो मृण मृण जीवसे जीवसैति जीवसे परिणः नो हेतिः हेति रुद्रस्य रुद्रस्य वृद्यात् वृद्यात् परि परिद्वेषस्य द्वेषस्य धर्मतिः धर्मधर्महि धर्मधरिति धोमतिः महीलात् दातिलीलात् अवस्थिर स्थिरा भगवद्भ्यः भगवद्भ्यस्तनुष्व भगवद्भ्यैति भगवानेभ्यः तनुष्वमीन्द्राः वीन्द्रस्तोकाय तोकाय तनायाय तनायाय मृड मृडैते मृड मेघस्तम शिवातम मेघस्तमेति मेघोत्तम शिवातम शिवः शिवातमेति शिवात्तम शिवो नः अस्समनाः सुमनाः भव सुमना इति सुमनाः भवेति भव परमे वृक्षे वृक्षायुधम् आयुधं निधाय निधाय वृत्तिं निधायेति निधाय वृत्तिं वसानः वसानाचार आचार शरणागं पिनाकं बिभ्रत् बिभ्रदागाहि आगाहि गहीने गहि विकीर्त्र विरोहित विकीर्त्रे विकीर्त्र विरोहित नमः विरोहिते विरोहित नमस्ते ते अस्तु अस्तु भगवः भगवैति भगवः यास्ते ते सहस्रं सहस्रां हेतयः हेतयोऽन्यम् अन्यमसत् अस्मनि निवारन्तु भवन्तुलाः तायिताः सहस्राणि सहस्रशः सहस्रशो बाह्वोः सहस्रशैति सहस्राक्षः बाह्वोस्तव तव हेतयः हेतयैः हेतयः तासामीशानः ईशान भगवान् भगवत्पराशीना भगवैते भगवतः पराशीना मुखा मुखा कृधि कृधीते कृधि असङ्ख्याता सहस्राणि असङ्ख्यातेत्यसङ्ख्याता सहस्राणि ये रुद्राः रुद्राभिः अभिभूम्यां भूम्यामिति भूम्यां तेषाभ्य सहस्रयोजने सहस्रयोजने वा सहस्रयोजनैति सहस्रयोजने अवधन्वानि धन्वानि तन्मसि तन्मसीति तन्मसि अस्मिन् माहति महत्यर्णवे अर्णवेऽन्तरिक्षे अन्तरिक्षे भवाः भवा अधि अधीत्यधि नीलग्रीवाः श्रीगण्ठाः नीलग्रीवाय नीलग्रीवाः श्रीगण्ठादिवं श्रीगण्ठायते श्रीगण्ठाः दिवाः रुद्राः रुद्राः उपस्थिता सर्वाधः अधक्षमाचराः क्षमाचरा इति क्षमाचराः वृक्षेषु षष्टिजाराः षष्टिजाराः नीलग्रीवाः नीलग्रीवा विरोहिताः नीलग्रीवा इति नीलग्रीवाः विरोहिताः विरोहिताः भूतानामधिपतयः अधिपतयो शिखासाः अधिपतय इत्यधिपतयः शिशिखासः शिखास इति शिखासाः कपर्दिन इति कपर्दिनाः तथा पादक्षिणाः पदक्षिणाय वृताः पदक्षिण इति पदक्षिणाः। ऐरवतायुधाः ऐरवतायुधाः तीर्थानि प्रचलन्ति प्रचलन्ति सदाहस्ताः प्रचलन्ति प्राचलन्ति सदाहस्तानि शङ्किनाः सदाहस्तानि सदाहस्ताः शङ्किनैवे शङ्किनाः अन्येषु विविध्यन्ते विविध्यन्ति पात्रेषु विविध्यन्ति विविध्यन्ति पात्रेषु विवादः विवादो जनान् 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 एतान्तश्च भूयाद्यसः भूयाद्यसश्च दिशाः दिशो रुद्राः रुद्रावितस्थिरे वितस्थिरे इति वीतस्थिरे नमो अस्तु रुद्रेभ्यः रुद्रेभ्यो ये ये दिवि दिव्येषाम् दिव्येषाम् येषां वर्षविशालः विशालस्तेभ्यः तेभ्यो दश दश प्राचीः प्राचीर्दक्षिणा दक्षिणा प्रदेशैः प्रदेशैर्देशैः प्रदेशैरोर्ध्वाः ऊर्ध्वा अन्तरिक्षे अन्तरिक्षे पादाः पादः पृथिव्यां पृथिव्यान्नम् अन्नमित्यन्नम् अश्वन्नोर्जम्। भद्रं वक्षेमाक्षजत्राः श्रीरङ्गैस्पष्टमागन्धस्थलोभिः विषेण देवहि संयदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति न कोशा विश्ववेदाः, स्वस्ति नस्ताक्षो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमो गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं कर्तासि, त्वमेव केवलं कल्मिदं ब्रह्मासि, त्वं साक्षादात्मासि। अतं वच्मि, सत्यं वच्मि, अवतु माम्, अवतु वक्तारमवेक्षितारमवत श्रोतारमपानपानवशिष्टा, अवपुरस्तादवामरात्तादवोत्तरात्तादव दक्षिणात्तादवधोपरिष्टा सर्वतो मां पाहि समन्तात्। वाङ्मयस्त्वं जन्ममयस्त्वं आनन्दमयस्त्वं ब्रह्ममयस्त्वं सत्यदानन्दाद्वितीयो नित्यं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदं त्वन्मयं दत्ता जायते, सर्वं जगदं योगिनाध्यायन्ति नित्यं। त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वं ज्योर्यस्त्वं चन्द्रमास्त्वमग्नस्त्वं ब्रह्मवोद्भवः सवराम् खनादिपौर्वमत्यार्या वर्णादनन्तरम् अरुष्वानपदपश्चात्रोपं बिन्दोत्तमं नादसन्धानं संहिता सन्धिः शैषा गणेशविद्या गणकरुचिः विशरद्गायत्री छन्दः गणपतिर्देवता गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नादन्त्य प्रचोदयात्। एकदन्तं चतुरहस्तं वासवं कुशधारणं गदां च वरदं दस्तिं बिभ्राणं मोषकध्वजं रक्तं लम्बोदरं सोत्प्रकर्णं रक्तं च वाससं रक्तगन्धानलिप्ताङ्घं रक्तपुष्पैः सुपूजितं भक्तानकं गणं देवं जगत्कारणपत्यतम् आविर्भोजं सृष्ट्याधो प्रकृते पुरुषात् परम् एवं ध्यायति यो निःसंशयोगी योगिनां वरः। ॐ नमो भूतपतये नमो गणपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशने शिवसुताय वरदमूर्तये नमो नमः। एतदथर्वणशीर्षमधीतेः सद्ब्रह्मा भूयाय कल्प्यते, सुसर्वसुखमेधते, सुसर्वपातकाः प्रमुच्यते, सायमधीयानादरसकृतं वा पुन्नाशयते, प्रातरधीयानाशयते, सायं प्रातः प्रियञ्जानः पाप अपापो भवति, सर्वत्रादय्यानापविघ्नो भवति, धर्ममर्थं ज्ञानं आक्षं लभते, यजमाः यदास्यति, सपापीयान् भवति। युक्तक्रमेणेव दलेर्मये संवेदान्तवेद्यं सुमप्रमेयं निरामयं शान्तं महासहायं त्रिलोचनं निष्कलमद्वितीयं स्वच्छं निराकारमसङ्गमद्भुतं चैतन्यमात्मानमनं महान्तं सबोजकः पञ्चमहापपादकैर्युक्तोपमिक्तिः स्वरूपमेदेः रुद्राजवाकेन दिने द्विदेजुधा अपशिष्टगिन्तुं समलिङ्गमूर्ध्नेयम्। ॐ ब्रह्महत्यात्पोता भवत पृच्छा पृच्छात्पोता भवत समान् भवत सधारुद्रजाप्येव भवत इत्याह भगवान् कालाग्नरुद्रः। सहनः भवत सहनो भुनक्तु सह वीर्यं करवामहे तेजस्वनामधेतमस्तमाविद्विषामहे। ॐ शान्तिः शान्तिः शान्तिः। वाङ्मे मनसः प्रतिष्ठिता मनो मे वाच प्रतिष्ठिता मावरावन्मयेरि वेदस्य मानेस्तृतं मे पहायेन्द्रनेनाधीतेन अहोरात्रां चन्ददां व्रतं वदिष्यामि सत्यं वदिष्यामि तन्मामवद तद्भक्तारमवत्तवत भक्तारमवत भक्तारम्। ॐ शान्तिः शान्तिः शान्तिः। देवी ह्याग्र आसीत् सैव जगदन्तमसृजत। कामकलेति विज्ञायते शृङ्गारकलेति विज्ञायते। तस्या एव ब्रह्मा अधिजनत विष्णुरधि जनत रुद्रो अधिजनत गन्धर्वाप्सरसः वादित्रवादिनाः समन्तादधि जनत भाग्यमधि जनत सर्वं शाक्तमधि जनत सर्वमधि जनत अण्डजोस्फेदतमग्बिज्यं जलायुजं यत्किञ्चेतत्प्राणिस्थावरजङ्गममनुष्यमधि जनत। सैषा परा शक्तिः सैषा शाम्भवी विद्या कार्यविद्येति वा आदिविद्येति वा सादिविद्येति वा रहस्यमामां वाच प्रतिष्ठां प्रज्ञानं ब्रह्मेति वा अहं ब्रह्मेवाहमस्मेति वा भाव्यते। तत्त्वमसीत्यैव सम्भाष्यते। अयमात्मा ब्रह्मेति वा ब्रह्मेवाहमस्मेति वा योऽहमस्मेति वा सोऽहमस्मेति वा योऽसौ सोऽहमस्मेति वा भाव्यते। सैषा षोडशी श्रीविद्या पञ्चदाक्षरे श्रीमहात्रिपुरसुन्दरी बालाम्बिकेति वा बगलेति मातङ्गेति स्वयंवरकल्याणेति चण्डेश्वरी चामुण्डेति वाराही तिरस्करणे राजमातङ्गेति वा सुखश्यामलेति वा अश्वारूढेति वा प्रच्छिङ्गिना धूमावती सावित्री गायत्री सरस्वती ब्रह्मानन्दकलेते अचोऽक्षरे परमे व्योमन्यस्वन् देवा अधिविश्वेन चेतः यस्तन्न वेदकमृजाकरिष्ठते या यत्तद्वदस्थ इमे समाजते इत्युपनिषदः। శతాచారాయణం సర్వాయణం శ్రీపతయే నమః మహేశ్వరాయ నమః ఈశ్వరాయ నమః సర్వేశ్వరాయ నమః సహస్రాక్షం సహస్రపాదే నమః వరీయస్య నమః వరదాయ నమః ముంజాయ నమః శంకరాయ నమః మహేశ్వరాయ గంగాధరాయ సౌరాధరాయ పరాదిగురాయ నమః సర్వజ్ఞం సర్వదేవాయ ప్రతికంగణే జటాధరాయ నమః చంద్రపీడాయ చంద్రమౌళయే నమః విదుషే నమః విశ్వే మహేశ్వరాయ నమః విదాం సర్వదందాయ కపాలిని లోహితాయ నమః ధ్యానదానజనంతే భరత్యజ్ఞం గౌరీపుత్రే గణేశ్వరాయ నమః ఉత్తమజ్ఞాయ నమః సుమజ్ఞాయ నమః శివజ్ఞ సత్యవ్రతనాయ నమః ధ్యానగమ్యాయ నమః దృఢవజ్ఞాయ నమః దేవదేవాయ నమః దేవజ్ఞాయ నమః వామదేవాయ నమః మహాదేవాయ నమః వాచాయ నమః గరుడాయ నమః విషాయ నమః విశ్వరూపాయ సౌరాక్షాయ నమః సర్వవీరాయ నమః శ్రీమత్తరాయ నమః సర్వగుణాయ నమః సర్వవాహనాయ వీశాయ నమః వినాయకనాయ నమః గర్భాంగినాయ నమః చిత్రమేశాయ నమః ఇంద్రాయ నమః ఈశ్వరాయ నమః మహాయోగినే నమః చిరాయ నమః కాలకాలాయ నమః మృతువాసాయ నమః పరమాత్మనే నమః గౌడాయ నమః మృదాకేశాయ నమః పురవాసాయ నమః ధ్రువాసాయ నమః ధర్మే నమః నిర్మధ్వాయ ప్రదత్యజ్ఞపాద అవికృతం. ఓం పరాయణాయ सूर्य ज्योतिष्कृतासि सूर्य तत्सूर्यस्य देवत्वं तस्मात् त्वं बुद्ध्या कर्तोर्पिता तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रोमं द्यौरुपस्थे दैव सूर्यं विश्वेन्द्रस्य भक्षता या देवा उदिता सूर्यस्य निरग्गः सप्तवृतानि। कृष्णेन रजसा वर्तमानो देवानो यथा सदमित्रुधे सन्नप्रायुवो रक्षितारो दिवे दिवे पर्याणं वरुणं गो सोमामश्विना सरस्वतीन सुभगामयस्करत्। ग्रामाणः भवस्तदश्विना शृणुतन्धिष्ण्यायुवम्। पूषाणो यथा वेदा सामसद्वृते रक्षिता वायुरदभ्यस्वस्तये। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। सूरचक्षुषो विश्वे नो देवा अवसागमन्यः। स्तुष्टिवाक्तोंसस्तनोभिर्व्याशेम देवहीतन्यदायोः। अन्ते देवा यत्र आनश्चक्रादरसंहन्तनोना। त्रासो यत्र पितरो भवन्ति मानो मध्यायैर्षदायर्गन्तो। देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम्। संक्रन्दानो निमिषये कवीरशतकोऽसीनाजयत्सागमिन्द्रः। इन्द्रेण जयत तत्सात्वयुधो नरैषो हस्तेन कृष्णा। सङ्काशिष्टरित्सोमवामाः प्रतीताभिरस्ता। सेना प्रवरणो वीरो अभिसत्त्वा सहोजा इन्द्रामिन्द्ररथमातिष्ठ गोविदो। मद्गोसा जाता अनो वीरयध्वमिन्द्रगो सखायो अनुसगोरावध्वम्। दुष्यवनः प्रोतनाशाला युद्धोऽस्माकं गोसेना अवतु प्रयुत्सु। देवसेनानामभिभञ्जतीनां जयन्। यन्तीनां मरुतो यत्वग्रम्। महामानसान् भवनक्ष्यमाणां घोषो देवानां जयतामुदस्था। रुद्रहन् वाजिनान् वाजीनां युद्रथानां जयतां युद्धघोषाः। अस्माकं वीरा उत्तरे भवन्त्वस्मां देवा अवदाहवेषु। अभिप्रेहिणर्ताहरत्सुशोकैरन्देन मित्रास्तमासा सचन्तान्। गच्छामित्रान् प्रपद्यस्व मामीशां कञ्चनोच्छीषः। गुरावः सन्तु बाहवो नादृश्या यथा साधा। पाङ्गो हततमसाभौ व्रतेन यथामि अन्यो अन्यन्न जानन्। तन्न इन्द्रो बृहस्पतिरदितिः शर्मा यच्छतु विश्वाः शर्मा यच्छतु। गुरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानो देवा मादन्तु। ओम दृढ़ाय नमः वशिष्ठाय नमः सर्वाय आकूतिमग्निं प्रयुजग् स्वाहा मनो मेधामग्निं प्रयुजग् स्वाहा। प्रजापातये मनावे स्वाहा अग्नये वैश्वानराय स्वाहा। विश्वोराय ईषुद्यदिद्युम्नं प्रोणीत पुष्यते स्वाहा। अग्निश्चेदं कारिष्यतः। देवेभ्य इदमस्तु हव्यमरिष्टात् त्वमुदीहि यज्ञे अस्मिन्। सहासस्पुत्रो अद्भुतः। पुरीष्यः पुरप्रियोऽग्ने सर्वं तदस्तु ते घृतं तच्चोषस्वय विश्य। सर्वं तदस्तु ते घृतं तच्चोषस्वय विश्य। राजस्पोषेण सविषामदन्तोऽग्ने मादे प्रतीवेशानिशाना। हिरम्मदं बृहदुक्थं यदत्रं केदारमग्निं प्रदानाससासहिं। येस्तेनायचतुष्कारास्ताग्गस्ते अग्नेऽपि दधाम्यास्ये। एकक्षेष्वघायवस्ताग्गस्ते दधामि जम्भायो। यो अस्मभ्यामरादीयाद्यश्चानोद्वेषादेतनः। निन्दाद्यो अस्मान् दिप्सा च सर्वं तन्मस्मि सा कुरु। सद्योषितक्षत्रं जिष्णो यस्याहमस्मि पुरोहितः। शृणोमि ब्रह्माणामित्राणन्नायामि स्वाहा। तारिषपूर्जन्नो देहि त्रिपदे चतुष्पदे। पुनस्त्वादित्यारुद्रावसावः पुनर्ब्रह्माणो वसुनीतयज्ञैः। कैलासवासिने नमः सर्ववासिने नमः सर्वगते हिरण्यगर्भाय हरिणाय पुरुषाय नमः ओर्गोजाय पुरस्त्रे नमः भूतलाय भूतपते येन बुद्धिधा मातृभक्तस्य श्रद्धा एवं त्वयिनान्यते कोऽस्ति न कर्म लिप्यते नरे। तादृस्ते प्रेत्याभिगच्छन्ति ये के चात्मनो जनाः। तद्धावासोऽन्यानत्येति तिष्ठन्तस्मिन्नपो मातरिष्वा ददाति। तदन्तरस्य सर्वस्य तदु सर्वस्यास्य बाह्यतः सर्वभूतेषु चात्मानन्दतो न विजोगुप्सते। तत्र को मोहः कः शोकः एकत्वं पश्यतः। शाश्वतेभ्यः समाप्याः ततो भूया इव ते तमो यो विद्यायाः स्थिते सुश्रुमधीराणान्येन स्तम्भे च चक्षिरे यावद्यन्ते त्वा विद्ययामृतामश्नुते। ततो भोजाय सुश्रमधीराणान्येन स्तत्त्वे च चक्षिरे विनाशेन मृत्युस्ते त्वा सम्भूत्यामृतामश्नुते। सहस्रनाम पूजा समाप्तः। सत्त्वं भूषण्णभाव्रोण सत्यधर्माय दृष्टये स्मरा कृतस्मरा यस्मज्जोहुराणमेन भूयिष्ठान् ते नमः मुक्तिं विदेम। ब्रह्मा पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्ति। हर हर महादेव। अंबिकाय नमः। ॐ ऊर्ध्वाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिंगाय नमः। ऊर्ध्वलिंगाय नमः। हिरण्याय नमः। हिरण्याय नमः। हिरण्यलिंगाय नमः। हिरण्यलिंगाय नमः। सुवर्णाय नमः। सुवर्णाय नमः। सुवर्णलिंगाय नमः। सुवर्णलिंगाय नमः। भवाय नमः। भवाय नमः। भवलिंगाय नमः। भवलिंगाय नमः। सर्वाय नमः। ॐ सर्वलिंगाय नमः। ॐ सर्वलिंगाय शिवाय नमः। ॐ शिवाय ॐ शिवलिंगाय नमः। ॐ शिवलिंगाय नमः। ज्वलाय नमः। ॐ ज्वललिंगाय नमः। ॐ आत्माय नमः। ॐ आत्मलिंगाय नमः। శ్రీ పార్వతీ చంద్రమౌళేశ్వర దేవాలయంలో ఈరోజు ఉదయం నుంచి కూడా గణపతి పూజ, పుణ్యావాచనము, పంచగవ్య ప్రాశన, నవగ్రహ మండపారాధన జరిగినది. తొందరము శివామి లక్ష బిల్వార్చన కార్యక్రమం జరిగింది. లక్ష బిల్వార్చన అంటే అందరికీ ఒక అనుమానం రావచ్చును. లక్ష బిల్వములు ఎలా వేసేశారు బ్రాహ్మణులు అనేటువంటి ఆలోచన చాలామందికి వచ్చింది. ఇక్కడ జరిగేటువంటి కార్యక్రమం ఏమిటంటే, బయట బ్రాహ్మణులు చెబుతున్నారు. లోపల అనువాదము ఒక సహస్రము ముగ్గురు బ్రాహ్మణులు చెప్పులు చెప్పారు. ఒకసారి చెప్పేటువంటి మంత్రము ముగ్గురు బ్రాహ్మణులు కలిపి 3 సహస్రములైనా ఒకేసారి. అది గ్రహించండి. అందరికీ కూడా అది ఒక ఆలోచనలో ఉండిపోయింది. అందరికీ కూడా అది ప్రతి ఒక్కరికి కూడా మనిషి మనిషికి పేరు పేరున చెప్పేటువంటిది లక్ష అర్చన. మనము లక్షనామములు చెప్పాలంటే 3 రోజుల కాలం పడుతుంది. అదే కోటి బిల్వార్చన చేయాలంటే నెల రోజుల కార్యక్రమము. అది గ్రహించుకోమని నా యొక్క ప్రార్థన. ఇక్కడ చెప్పేటువంటి 3 పారములు ఒకే మంత్రమును 3 సార్లు చెప్పారు ముగ్గురు బ్రాహ్మణులు. అంటే ఎంతైంది? 3 3 ఎంతైంది? 3 3 ఎంతైంది అప్పుడు? అది గ్రహించుకోమని నాకు. అలాగనే ఉదయం నుంచి కూడా ఇంత కార్యక్రమం చేసుకుంటే మన గ్రామంలో ఎంత లక్షల ప్రార్థన జరుగుతుంది. ఎక్కడా జరగని స్థాయిలో ఇక్కడ కార్యక్రమం జరిగిందంటే ఎంతమంది రావాలి? ఇంత కార్యక్రమం మన గ్రామ సంక్షేమం గురించి మన ముందు అందరం సౌఖ్యంగా ఉండాలని చేస్తున్నటువంటి కార్యక్రమం. ఈ కార్యక్రమం చేయడమే అంటే అరుదు. ఇప్పుడు ఆ యొక్క పాప చేత కుంకుమ పూజ చేయించేయండి. రోగ అలంకారం అవుతుంది అమ్మవారికి. మంచిగా వృషభానికి అడ్డు లేకుండా చక్కగా నిలబడండి అయ్యా. కర్పూరగౌరం సంసారసారం భుజగేంద్రహారం అనావయంతం కమలయానవిద్యే భవం భవామి దైనమామి ఓం భవాయ చంద్రచూడాయ నిర్గుణాయ గుణాత్మనే నారాయణాయ గజారూఢాయ భీమాయ వ్యాఘ్రధర్మాధరాయ చ వసూనాం పదయేభ్యः గౌరీకాంతాయ మంగళం తస్మాద్భూతదేహాయ జ్ఞానవిద్యామనేమినే రుద్రాక్షమాలాభూతాయ వ్యోమకేతాయ మంగళం సూర్యచంద్రాగ్నినేత్రాయ నమః కైలాసవాసినే సచ్చిదానందరూపాయ బ్రహ్మదేవాయ మంగళం పృథ్వీజాయ రుద్రాయ భీమశంకరాయ ఓం నమః శివాయ శివాయ. शिवाय शिवाय नमः। ॐ नमः शिवाय शिवाय। మృత్యుంజయ పాహి మృత్యుంజయ పాహి మృత్యుంజయ పాహి మృత్యుంజయ మహాదేవ శంభో మహాదేవ శంభో మహాదేవ గంగాధర మృత్యుంజయ పాహి మృత్యుంజయ పాహి మృత్యుంజయ పాహి మృత్యుంజయ చంద్రశేఖర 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 వాయోరాయతనం వేద ఆపో why వాయోరాయతనం ఏవం వేద ఆయతనవాన్ భవతి ఆయతనవాన్ భవతి। పశ్యత।